हरि ओम शुक्लांबरधरं विष्णुं शशिवर्णं तत्पुजं प्रसन्नं ध्यायेत् सर्वविघ्नोपशान्तये वागीशाद्याः समग्रया सर्वार्थानां उपक्रमे यं नत्वा गतकृत्याजो तं नमामि गजाननं दोर्भिर्युक्ता चतुर्भिः स्फटिकमणिमयीमक्षमालां हस्ते नैकेन पद्मं शिरमं पुस्तकं चापरेण भाषा भासमाना समाना सामे वाग्देवतेयं निवसतु वदने सर्वदा सुप्रसन्ना कूजन्तं राम रामेति मधुरं मधुराक्षरम् आरुह्य कविताशाखां वन्दे वाल्मीकिकोकिलं वाल्मीकिर्मुनिसिंहस्य कवितावनचारिणः शृण्वन् रामकथानादं कोनयादि पराङ्गतिं यः पिबन् सततं रामचरितामृतसागरं मधुरतस्तं मुनिं वन्दे व्राजेतमकल्मषं गोष्पदीकृतवाराशिम् अशकीकृतराक्षसं रामायणमहामाला रत्नं वन्दे नीलात्मजम् अंजनानंदनं वीरं जानकी शोकनाशनं कपीशमक्षगन्धारं वन्दे लङ्काभयङ्करम् उल्लङ्घ्य सिन्धो जलं सलीलं यशोकवग्निं जनकात्मजाया आधाय तेनैव ददाह लङ्कां नमामिदं प्राञ्जलिराञ्जनेयम् आञ्जनेयमतिपाटलान्नं काञ्चनादिगमनीयविग्रहं पारिजाततर्मूलवासिनं भावयामि पवमानन्दनं यत्र यत्र रघुनाथकीर्तनं तत्र तत्र गतमस्तकाञ्जलिं बाटवारि परिपूर्णलोचनं मारुतिं नमदराक्षसान्तकं मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वादात्मजं वानरयूथमुख्यं श्रीरामदूतं शिरसा नमामि यत्कर्णाञ्जलिसम्पुटैरग्रह सम्यक् प्रपत्यादरात्वा वाल्मीकिर्वदनारविन्दगलितं रामायणाख्यं मधु जन्मव्याधिजराक्तिमरणैः अत्यन्तसौपुत्रं संसारं स विहाय गच्छति भगवान् विष्णोर्पदं शाश्वतं तद्वसमासन्धियोगं समदरोपरदात्तवाक्यबद्धम् रघुवरचरितं मुनिप्रणीतं दशरथवदं निशामेद्वं वाल्मीकिगिरिसम्भूता रामसागरगामिनी पुनादमूलं पुण्या रामायण महानदी श्लोकसारसमागीर्णं सर्गकल्लोलसङ्कुलं काण्डग्रामामीनं वन्दे रामायणान्नो वेदवेद्ये परे पुंसिजाते सदात्मजे वेदप्राचे दादासि साक्षात् रामायणात्मना वैदेही सहितं सुरुद्रमदले इमे महामण्डपे मध्ये पुष्पवासने मणिमे वीरासने स्थितम् अग्रे वाचयति प्रपञ्चनुदे त्वं मुनिभ्यः परं व्याख्यान्तं वरदादिभिः परिवृतं रामं भजे श्यामळम् वामे भूमिसुधा परश्च हनुमान् पश्चात् सुमित्रासुतः शत्रुघ्नो वरदस्य वासुदलयोर्वायुवादिकोणेषु च सुग्रीवस्य विष्णुश्चैव राजधारासुतो जाम्बवान् मध्ये नीलसरोजकोमलरुचिं रामं भजे श्यामळम् नमोऽस्तु रामाय लक्ष्मणाय देवी च तस्यै जनकात्मजाय नमोऽस्तु रुद्रेन्द्रमाल्येभ्यो नमोऽस्तु चन्द्रार्कवर्गणेभ्यः रामाय रामभद्राय रामचन्द्राय वेसे रघुनाथाय नाथाय सीताय पदे नमः धर्मात्मा सत्यसन्धश्च रामो दाशरथि पौरुषेच्छा प्रतिग्रन्थं शरणं जय रावणिं सागरदेव प्रपन्नाय तवास्मि दीययाजते अभयं सर्वभूतेभ्यो ददाम्येतत्प्रदं मम मानिषादप्रसिष्टां त्वम् अगमशाश्वती समायत्र उञ्चमिथुनादेकम् अवधि काममोहितं जानकीकान्तस्मरणं जय जय राम राम आंजनेय स्वामिना जय प्रेमेन्द्र सद्गुरुनाथ महाराज की जय तथा पुरुषमानां वृद्धानां तैः सुकृतगणैः शोचतामेव रजनी दुःखेन व्यतिवर्तत रजन्यां सुप्रभातायां भ्रातरस्ते सुकृत्कृताः मन्दाकिन्यां उदं जप्यं कृत्वा राम उपागमन् तूष्णीं ते संवासिना न कश्चित् किञ्चिदब्रवीत् भरतस्तु सुहृन्मध्ये रामं वचनमब्रवीत् सान्विता मामिका माता दत्तं राज्यमिदं मम तद्ददामि तवैवाहं भुङ्क्ष्व राज्यमकण्टकम् महदेवाम्बुवेगेन भिन्नः सेतुर्जलागमे दुरावारं त्वदन्येन राज्यकण्ठमिदं महत् गतिं करैवाश्वस्य ताक्ष्यस्येव वदत्रिणः अनुगन्तुं न शक्तिर्मे गतिं तव महीपते सुजीवं नित्यस्तस्य यः परैरुपजीव्यते रामतेन तु दुर्जीवं यः पुरानुपजीवते पुरानुपजीवति यदा तु रोपितो वृक्षः पुरुषेण विवर्धितः ह्रस्वकेन दुरारोहो रूढस्कन्धो महाद्रुमः स यदा पुष्पितो भूत्वा फलानि न निदर्शयेत् सदां नानुभवेत् प्रीतिं यस्य हेतो पुरो प्ररोपितः येषोपमा महाभावो तमत्तं वेत्तुमर्हसि यदि त्वम् अस्मान् वृषभो भर्ता भृत्यान्न शादिः
क्षेणयत्वमाय पश्यन्वग्र्याश्च सर्वशः प्रतपन्तमिवादित्यं राज्ये सितमरिन्दमम् तव अनुयानेकाकुश्च मत्ता नन्दन्तु कुञ्जराः अन्तःपुरगताः नार्यो नन्दन्तु सुसमाहिताः तस्य साद्वित्यमन्त्यन्त नागरा विविधा जनाः भरतस्य वचः श्रुत्वा रामं प्रत्यनुयाचतः तमेवं दुःखितं प्रेक्ष्य विलपन्तं यशस्विनम् रामः कृतात्मा भरतं समाश्वासयदात्मवान् नात्मनः कामकारोऽस्ति पुरुषोऽयमनीश्वरः अतश्चेदरतश्चैनं कृतान्तः परिकर्षति सर्वे क्षयान्ता निचयाः पतदान्ताः समुच्चयाः संयोगा विप्रयोगान्ता मरणान्तं च जीवितम् यदा फलानां पक्वानां नान्यत्र पतनाद्भयम् एवं नरस्य जातस्य नान्यत्र मरणाद्भयम् यदा कालं दृढस्तूनं जीर्णं भूत्वा वसीदति तदा वसीदन्ति नरा जरा मृत्युसङ्गताः अत्येति रजनीया तु सा न प्रतिनिवर्तते यात्येव यमुना पूर्णा समुद्रं लवणार्णवम् अहोरात्राणि गच्छन्ति सर्वेषां प्राणिनामिह आयुंसि क्षपयन्त्याशु ग्रीष्मे जलमिवांशवः आत्मानमनुशोच त्वं किमन्यो अनुशोचसि आयुषे हीयते यस्य सिद्धस्य च गतस्य च सहैव मृत्युर्व्रजति सह मृत्युर्निशीदति गत्वा सुदीर्घमध्वानं सह मृत्युर्निवर्तते घातेषु वलयः प्रातः स्वेदा चैव शिरोरुगा जरया पुरुषो जीर्णः किं हि कृत्वा प्रभावयेत् नन्दन्त्युदित आदित्ये नन्दन्त्यस्तमितेरवौ आत्मनो नावबुध्यन्ते मनुष्या जीवितक्षयं हृष्यन्ति ऋतुमुखं दृष्ट्वा नवमिहागतं ऋतूनां परिवर्तेन प्राणिनां प्राणसंक्षयः यदा काष्ठं च समेयातां महार्णवे समेत्य च विवेयातां कालसमासाद्य कञ्चन एवं भार्या च पुत्रा च ज्ञातय च धनानि च समेत्य विवधावन्ति ध्रुवो येषां विना भवः नात्र कश्चित् भावं प्राणी समीवर्तते तेन तस्मिन् सामर्थ्यं प्रेतस्यास्त्यनुशोचित अनुशोचतः यदा हि सार्धं गच्छन्तं ब्रूयात् कश्चित् प्रतिष्ठितः अहमप्यागमिष्यामि पृष्ठतो भवतामिति एवं पूर्वैर्गतो मार्गः पितृपैतामहो ध्रुवः तमापन्नः कथं शोचेत् यस्य नास्ति व्यतिक्रमः वयसः पतमानस्य शोधसो वानिवर्तिनः आत्मा सुखे नियोक्तव्यः सुखभाजः प्रजास्पदाः धर्मात्मा स शुभैः कृष्णैः क्रतुभिः चाप्तदक्षिणैः दूतभावो गतस्वर्गं पिता न पृथिवीपतिः भृत्यानां वर्णात् सम्यक् प्रजानां परिपालनात् अर्थादानाश्च धर्मेण पिता न स्त्रीतिवङ्गतः कर्मभिस्तु शुभैरिष्टैः कर्तुभिः चाप्तदक्षिणैः स्वर्गं दशरथ प्राप्तः पिता न पृथिवीपतिः दृष्ट्वा बहुविधैर्यज्ञे भोगांसावाप्य पुष्कलान् उत्तमम् चायुरासाद्य स्वर्गतः पृथिवीपतिः आयुरुत्तममासाद्य भोगानपि च राघवास न शोच्यः पिता तादः स्वर्गतः सकृतः सदाम् स न शोच्य पिता तादः स्वर्गतः सत्कृतः सदाम् स जीर्णं मानुषं देहं परित्यज्य पिताहिनः दैवीं वृद्धिमनुप्राप्तो ब्रह्मलोकविहारिणीम् तं तु नैवं विद कश्चित् प्राज्ञः शोचितुमर्हति त्वद्विदो मद्विदश्चापि श्रुतवान् बुद्धिमत्तरः एते बहुविधा शोका विलापरुदिते तदा वर्जनीया हि धीरेण सर्वावस्थासु धीमता स स्वस्थो भव शोको यात्वा चावसताम्बुरीम् स
सस्वस्थो भवमाशोको यात्वा चावसतां पुरीं तदा वित्रा नियुक्तोऽसि वशिनावतांवर यत्राहमपि तेनैव नियुक्तः पुण्यकर्मणा तत्रैवाहं करिष्यामि विदुर आर्यस्य शासनम् न मया शासनं तस्य त्यक्तुं न्यायमरिन्दम तत्त्वया विदधा मान्यं स वै बन्धुः स न पिता तद्वजः विदुरेवाहं सम्मतं धर्मचारिणां कर्मणा पालयिष्यामि वनवासेन राघव धार्मिकेनानुशंसेन नरेण कुरुवर्तिना भवितव्यं नरव्याघ्र परलोकं जिगीषदा आत्मानमनुदिष्टत्वं स्वभावेन ऋषभ निराम्य तु शुभं वृत्तं विदुर दशदस्य नः इत्यमुक्त्वा वचनं महात्मा विदुर्निदेश प्रतिपादनार्थं यवीयसम्प्रादनमत्तवच्च प्रभुर्मुहूर्तात् वीरराम रामः इत्याशय श्रीमद्रामायणे वाल्मीकिआदिकाव्ये अयोध्याकाण्डे रामवाक्यं नाम पञ्चाधिकशततमः सर्गः श्रीहरे नमः श्रीहरे नमः श्रीहरे नमः जानकीकान्तस्मरणं जय जय राम रामाञ्जनेय स्वामिनः जय एवं उक्त्वा दुविरदे रामे वचनमत्तवत् ततो मन्दाकिनी तीरे रामं प्रकृतिवत्सलम् उवाच वरदचित्रं धार्मिको धार्मिकं वचः को हि स्यादीदृश ईदृशो लोके यादृश त्वम् अरिन्दम न त्वां प्रव्यदये दुःखं प्रीतिर्वा न प्रकर्षयेत् सम्मदच्चासि वृद्धानां तां स पृच्छसि संशयान् यदा मृतस्तदा जीवन् यदा सति तदा सति यस्यैष बुद्धिलाभः स्यात् परितप्येत केन सह परावरज्ञो यश्च स्यात् तदा त्वं मनुजाधिप सत्वं व्यसनं प्राप्य न विषीदितुमर्हति अमरोपम् असत्त्वस्त्वं महात्मा सत्यशङ्करः सर्वज्ञः सर्वदर्शी च बुद्धिमान् चासि राघव न त्वामेवं गुणैर्युक्तं प्रभवा भव कोविदम् अविशक्यतमं दुःखं आसादयितुमर्हति एवमुक्त्वा तु भरतो रामं पुनरदा ब्रवीत् प्रोषिते मय्यत् पावं मात्रावत्कारणात् कृतं क्षुद्रया तदनिष्टं मे प्रसीदतु भवान् मम धर्मबद्धेन बद्धोऽस्मि तेनैवां नेहमातरं हन्मि तीव्रेण दण्डेन दण्डार्कां दण्डपापकारिणीं कथं दशदाज्जातः शुद्धाभिजनकर्मणः जानन् धर्ममधर्मिष्टं कुर्यां कर्म जुगुप्सितं गुरुक्रियावान् वृद्धश्च राजा प्रेतः पितेति च तादं न परिकर्केयं दैवतं चेति संसदि को हि धर्मार्थयो हीनं ईर्षं कर्म किल्बिषं श्रिया प्रियं शिगीषु सन् कुर्यात् धर्मज्ञ धर्मविद् अन्तकाले भूतानि मुह्यन्तीति पुरा श्रुति राज्ञैवं कुर्वता लोके प्रत्यक्षं सा श्रुतिकृता साद्वर्तम् अभिसन्धाय क्रोधान्मोहाच्च साहसात् तादस्य यदधिक्रान्तं प्रत्याहरतु तद्भवान् पितुर्गी समधिक्रान्तं पुत्रो यत् साधु मन्यते तदपत्यं मदं लोके विपरीतम् अतोऽन्यदां तदपत्यं भवानस्तु मा भवान् दुष्कृतं पितुः अभिपत्ता कृतं कर्म लोके धीरविगर्हितं कैकेयीं मां च तादं च सुहृदो बान्धवांसनः पौरजानपदान् सर्वा त्रादु सर्वमिदं भवान् क्व चारण्यं क्व च शास्त्रं क्व जटा क्व च पालनम् ईदृशं व्यागतं कर्म न भवान् कर्तुमर्हति एष हि प्रथमो धर्मः क्षत्रियस्याभिषेचनं येन शक्य महाप्राज्ञ प्रजानां परिपालनं कश्च प्रत्यक्षमुत्सृज्य संशयस्तम् अलक्षणम् आयदिस्तं चरेद्धर्मं क्षत्रबन्धुरनिश्चितम् अध क्लेश च मेव त्वं धर्मं चरितुमिच्छसि धर्मेण चतुरो वार्णान् पालयन् क्लेशमाप्नुहि चतुर्णाम् आश्रमाणां हि गार्हस्थ्यं श्रेष्ठमाश्रमम् चतुर्णाम् आश्रमाणां हि गार्हस्थ्यं श्रेष्ठमाश्रमम् प्राहुर्धर्मज्ञाः तं कथं त्यक्तुमर्हसि
श्रुतेन बालः स्थानेन जन्मना भवदोऽख्यहं सगतं पालयिष्यामि भूमिं भवति तिष्ठति हीनबुद्धि गुणो बालो हीनः स्थानेन चाभ्यहं भवदा च विना भूतो न वर्तयितुमुत्सहे इदं निखिलमव्यग्रं राज्यं मित्रमगण्डकम् अनुषादि स्वधर्मेण धर्मज्ञ सखबान्धवैः त्वाविसिञ्चन्तु सर्वाः प्रकृतेः ऋत्विजः सवशिष्टा च मन्त्रमन्त्रकोविदाः अभिषिक्तत्वम् अस्माभिः अयोध्यां पालने व्रज विजित्य तरसा लोकान् मरुद्भिरिव वासवः ऋणानि त्रीण्युपाकुर्वन् दुर्हृदः साधु निर्हदन् सुहृदस्तर्पयन् कामैः त्वमेवात्रानुषादि माम् अद्यार्यमुद सन्तु सुहृदस्ते विशेषणे अद्यसि भीताः वलायन्ताम् दुर्हृदस्ते दिशोदश आक्रोशं मम मातुश्च प्रमृत्य पुरुषशव अद्य तत्र भवन्तं च पितरं रक्ष किल्बिषात् शिरसा त्वापि याचेऽहं कुरुष्व करुणां मयि बान्धवेषु च सर्वेषु भूतेष्विव महेश्वरः अदैतत्पृष्ठतः कृत्वा वनमेव भवानितः गमिष्यामि भवदा सार्धमप्यहम् तदा हि रामो वरदेन तां यदा प्रसाद्यमानः शिरसा महीपतिः न चैव चक्रे गमनाय सत्त्वान् मतिर्विदुर्तद्वचने व्यवस्थितः तदद्भुतं तदैर्यमवेक्ष राघवे समं जनो हर्षमवाप दुःखितः न यात्ययोध्याम् इति दुःखितो भव स्थिरप्रतिज्ञत्वम् अवेक्ष हर्षितः तं ऋत्विजो नैगमयूतवल्लभाः तदा विसंज्ञा शुकलाश्च मातरः तदा ब्रुवाणं भरतं प्रदत्तुः प्रणम्य नामं च ययाचिरे सः इत्याशे श्रीमद्रामायणे वाल्मीकि आदिकाव्ये चतुर्विंशतितम संहितायाम् अयोध्याकाण्डे भरतवचनं नाम षडधिकशततमः सर्गः। श्रीहरे नमः श्रीहरे नमः श्रीहरे नमः। जानकीकान्तस्मरणं जय जय राम रामाञ्जनेय स्वामिनः जय। पुनरेवं ब्रुवाणं तं भरतं लक्ष्मणाग्रजः प्रत्युवाच ततः सत्यतः उपपन्नमिदं वाक्यं यत्त्वमेव अभाषताः जातपुत्रो दशरथात् कैकेय्यां राजदत्तमात् पुरा प्रातः पितानस्य मातरं ते समुद्वहन् मातामहे समाशौषीत् राज्यशुक्लम् अनुत्तमम् दैवासुरे च सङ्ग्रामे जनन्यै तव पार्थिवः सम्प्रकृष्टो ददौ राजा वरमाराधितः प्रभुः तदसा सम्प्रदेशाव्य तव माता यशस्विनी अयाचत नरसेटं द्वौ वरवर्णि तव राज्यं नरव्याक्रमं प्रव्राजनं तदा तौ च राजा ददातस्यै नियुक्तः प्रददौ वरौ तेन वित्रागमप्यत्र नियुक्तः पुरुषशव चतुर्दश वने वासुमर्षाणि वरदानिकम् सोगं वनमिदं प्राप्तो निर्जनं लक्ष्मणान्वितः सीतया च प्रदित्वन्तः सत्यवादे सितपितुः भवानपि तदेत्येव पितरं सत्यवादिनं कर्तुमर्हति राजेन्द्र क्षिप्रमेवा विशेषणान् वृणान्मोचे राजानं मत्कृते वरद प्रभुं पितरं त्रायि धर्मज्ञं मातरं चाभिनन्दय श्रूयते हि पुराताद श्रुतिर्गीता यशस्विना गयेन यजमानेन गयेष्वेव पितॄन् प्रति पुत्रान्नो नरगाद्यस्मात् पितरं त्रायते सुतः तस्मात् पुत्र इति प्रोक्तः पितृन्यपादि सर्वतः येटव्या भगवपुत्रा गुणवन्तो बहुश्रुताः तेषां मयि समवेदानाम् अभिगसित् गयां व्रजेत् एवं राजर्षयः सर्वे प्रतीता राजनन्दन तस्मात् त्रायि नरसेठ पितरं नरगात् प्रभो अयोध्यां गच्छ भरत प्रकृति अनुरञ्जय शत्रुघ्न सहितो वीर सग सर्वे द्विजादिभिः प्रवेक्ष्ये दण्डकारण्यम् अहमप्यविलम्बयन् आभ्यां तु सहितो राजन् वैदेह्या लक्ष्मणेन च त्वं राजा भरत भव स्वयं नराणां वन्यानामहमपि राजरान् मृगाणां गच्छ त्वं पुरवरमध्य सम्प्रकृष्टः संहृष्टत्वहमपि दण्डकान् प्रवेक्ष्ये छायां ते दिनगर्भा प्रपादमानं
छायांते दिनकरा प्रभादमानं वर्षत्रं वरदकरोद्मूर्तिशीतां ये तेषामहमपि कानन द्रुमाणां छायांताम् अतिशयिनीं सुखी शयिष्ये शत्रुघ्न कुशलमधिस्तुते सहायः सौमित्रे मम विदितप्रधानमित्रं चत्वारस्तनयवरा वयं नरेन्द्रं सत्यस्तं वरदच्छराममाविषीद इत्यादि श्रीमद्रामायणे वाल्मीकि आदिकाव्ये चतुर्दशायां अयोध्याकाण्डे रामप्रतिवचनं नाम सप्ताधिकशततमः सर्गः। श्रीहरे नमः श्रीहरे नमः श्रीहरे नमः जानकीकान्तस्मरणं जय जय राम राम आञ्जनेय स्वामिना जय। आश्वासयन्तं वरदं जाबाले ब्राह्मणोत्तमः उवाच रामं धर्मज्ञं धर्माभेदमिदं वचः साधु राघवमाहूते बुद्धिरेवं निरर्तिका प्राकृतस्य नरस्यैव ह्याय बुद्धेर्मनस्विनः कस्य पुरुषो बन्धुः किं कार्यं कस्य केनचित् यदेको जायते जन्तुर्येक एव विनश्यति तस्मात् माता पिता चेति राम सज्जेत यो नरः उन्मत्त इव स ज्ञेयो नास्ति कश्चित् यदा ग्रामान्तरं गच्छन् नरः कश्चित् क्वचित् वसेत् उत्सृज्य च तमावासं प्रतिष्ठे दावरे हनीम् एवमेव मनुष्याणां पिता माता गृहं वसु आवासमात्रं गागुस्त सज्जन्ते नात्र सज्जनाः पितरं राज्यं परित्यज्य स नार्हसि नरोत्तम आस्तादुं कापदं दुःखं विषमं बहुकण्टकं समृद्धायाम् अयोध्यायाम् आत्मानमभिषेचय एकवेणिधराः नगरी सम्प्रतीक्षते राजभोगान् महार्घान् पार्थिवात्मज विगरत्वमयोध्यायां यदा शक्रस्त्रिविष्टपे न ते कश्चित् दशरथः त्वं च तस्य न कश्चन अन्यो राजा त्वमन्यस्य तस्मात् कुरु यदुच्यते बीजमात्रं पिता जन्तोः शुक्लं शोणितमेव च संयुक्तमृदुवन्मात्रा पुरुषस्य जन्म तत् गतस्य नृपतिस्तत्र गन्तव्यं यत्र तेन वै प्रवृत्तिरेषा मर्त्यानां त्वं तु मिथ्या विगण्यसे अर्थधर्मपराये तान् सोच्चामि नेतरान् ते हि दुःखमिह प्राप्य विनाशं प्रेत्य वेदिरे अट्टगा पितृदैवत्वम् इत्ययं प्रसृतो जनः अन्नस्योपद्रवं पश्य मृतो हि किमशिष्यति यदि मुक्तमिहान्येन देहमन्यस्य गच्छति दद्यात् प्रवसद श्राद्धं न तत्पत्य शनं भवेत् दानसंवनना ह्येते ग्रन्था मेधा विविकृता यजस्व देहि दीक्षस्व तपस्तप्यस्व सन्त्यज न स नास्ति परमित्येव कुरु बुद्धिं महामदे प्रत्यक्षं यत्तदादिष्ट परोक्षं पृष्ठतः कुरु सदा बुद्धिं पुरस्कृत्य सर्वलोक निदर्शिनीं राज्यं त्वं प्रतिगृह्णीष्व भरतेन प्रसादितः इत्याशय श्रीमद्रामायणे वाल्मीकि आदिकाव्ये चतुर्दशायाम् अयोध्याकाण्डे चाबालिवाक्यं नाम अष्टाधिकशततमः सर्गः। चाबालेस्तु वशस्तुत्वा रामः सत्यवतां मूर्खः उवाच परया सूक्त्या स्वबुद्ध्या चाभिवन्यया भवान् मे प्रियकामात्मम् वचनं यदि होक्तवान् अकार्यं कार्यसङ्काशम् अपत्यं पत्यसंमिदम् निर्मर्यादस्तु पुरुषः पापाचारसमन्वितः मानं न लभते सत्सु भिन्नचारित्रदर्शनः कुलीनम् अकुलीनं वा वीरं पुरुषमानिनं चारित्रमेव व्याख्याति शुचिं वा यदि वा शुचिम् अनार्यत्वार्यसङ्काशः शौचादीनस्तदा शुचिः लक्षण्यवदलक्षण्यो दुःशीलः शीलवानिव अधर्मं धर्मवेशेन यदीमं लोकसङ्करम् आविभत्से शुभं हित्वा क्रियां विधिविवर्जिताम्
कश्चेदयानः पुरुषः कार्यविचक्षणः बहुमंसति मां लोके दुर्वृत्तं लोकदूषणं कस्य यास्याम्यहं वृत्तं केन वा स्वर्गमाप्नुयाम् अनया वर्तमानोऽहम् वृत्त्याहीन प्रतिज्ञया कामवृत्तस्त्वयं लोकः कृष्णः संवर्तते यद्वृत्ताः सन्ति राजानः तद्वृत्ताः सन्ति प्रजाः सत्यमेवानुशंसं च राजवृत्तं सनातनं तस्मात् सत्यात्मकं राज्यं सत्ये लोकः प्रतिष्ठितः ऋषयश्चैव देवाश्च सत्यमेव इमे निरे सत्यवादी लोकेऽस्मिन् परमं गच्छति क्षयम् उद्विजन्ते यदा सर्पान् नराः अनृतवादिनः धर्मं सत्यं परो लोके मूलं सर्वस्य योच्योच्यते सत्यमेवेश्वरो लोके सत्ये पद्मा प्रतिष्ठिता सत्यमूलानि सर्वाणि सत्यान्नास्ति परं पदम् दत्तमिष्टं हुतं चैव तप्तानि च तवांसि च वेदा सत्यप्रतिष्ठानाः तस्मात् सत्यपरो भवेत् एकपालयते लोकम् एकपालयते कुलं मज्जत्येगो हि निरयः एक स्वर्गे महीयते सोगं पितुर्नियोगं तु किमर्थं नानुपालये सत्यप्रतिष्ठः सत्यं सत्येन समयीकृतः नैव लोभान्न मोहाद्वा न ह्याज्ञानात् तमोन्वितः सेतुं सत्यस्य भेत्स्यामि गुरो सत्यप्रतिष्ठवः असत्यसन्धस्य सदः चलस्यास्ति रचेतसः नैव देवानपितरः प्रतीच्छन्तीति न श्रुतं प्रत्यगात्ममिमं धर्मं सत्यं पश्याम्यहं ध्रुवं भारसत्पुरुषैर्चीर्णः तदर्थम् अभिमन्यते क्षात्रं धर्ममहं त्यज्य ह्यधर्मं धर्मसंहितं क्षुद्रैर्निशंसैर्लुब्धैश्च सेवितं पापकर्मभिः कायेन कुरुते भावं मनसा संप्रदार्य च अनृतं जिह्वया चाग त्रिदिवं कर्मपादकं भूमि कीर्त्य यशो लक्ष्मी पुरुषं प्रार्थयन्ति सत्यं समनुवर्तन्ते सत्यमेव भजेत्ततः श्रेष्ठं ह्यनार्यमेव स्यात् यद्भवान् अवधार्य माम् आगयुक्तिकरैर्वाक्यैरिदं भद्रं कुरुष्व कथं ह्यहं प्रतिज्ञाय वनवासमिवं गुरु भरतस्य करिष्यामि वचो हित्वा गुरोर्वचः स्थिरा मया प्रतिज्ञा गुरुसन्निधौ प्रगृह्यमाना सा देवी कैकेयी चाभवत्तदा वनवासं प्रसन्नेवं शुचिर्नियतभोजनः मूलैः पुष्पैः फलैः पुण्यैः पितॄन् देवांश तर्पयन् सन्तुष्ट पञ्चवर्गोऽहं लोकयात्रां प्रवर्तये आकुहः श्रद्धानः सन् कार्यविचक्षणः कर्मभूमिमिमां प्राप्य कर्तव्यं कर्म यच्छ्रुवम् अग्निर्वायुश्च सोमश्च कर्मणां फलवागिनां शतं क्रतूनाम् आगृत्य देवराट् तृतीयवङ्गतः तवां शुक्राणि चास्ताय दिवं यादामहाशयाम् अमृष्यमाणं पुनरुग्रतेजा निशम्य रत्नास्ति कहेतुवाक्यम् निशम्य तन्नास्ति कहेतुवाक्यम् अदाब्रवीत्तं नृपते तनूजो विगर्गमानो वचनानि तस्य सत्यं च धर्मं च पराक्रमं च भूतानुकम्पां प्रियवादितां च द्विजादिदेवादिति पूजनं च द्विजादिदेव अदितिपूजनं च पन्थानामाहुस्त्रिदिवस्य सन्तः तेनैव वाक्याय यदा अवदत्तम् एकोदयं सम्प्रतिपद्य विप्राः धर्मं चरन्तः सकलं यदावत् काङ्क्षन्ति लोकाः अप्रमत्ताः निन्दाम्यहं कर्म पितुकृतं तद् यस्त्वाम् अगृह्णात् विषमस्तबुद्धिम् बुद्ध्यानैवं विदयाचरन्तं सुनास्तिकं धर्मपदादभेदम् यदा हि चोरः स तदा हि बुद्धः तदागतं नास्तिकमत्र विद्धि तस्मात् यस्सङ्ख्यतमः प्रजानं न नास्तिकेन विमुखो बुधः स्यात्
पा त्वत्तो जना पूर्वधरेवराश्च शुभानि कर्माणि बहूनि चक्रुः जित्वा तदेवं च परं च लोकं तस्मात् द्विजा स्वस्ति उदं कृतं च धर्मे रदा सत्पुरुषैः समेता तेजस्विनो दान गुणप्रदान जित्वा तदेवं च परं च लोकं तस्मात् द्विजा स्वस्ति उदं कृतं च धर्मे रदा सत्पुरुषैः समेता तेजस्विनो दान गुणप्रदानाः अहिंसकाविदमलाश्च लोके भवन्ति पूज्या मुनयः प्रधानाः इति ब्रुवद्दौ वचनं सर्वशं रामं महात्मानम् अधीनसत्त्वम् उवाच सत्यं पुनरास्तिकं च सत्यं वचसान्वयं च विप्रः न नास्तिकानां वचनं ब्रवीम्यहं न नास्तिकोऽहं न च नास्ति किञ्चन समीक्षकालं पुनरास्तिकोऽभवम् भवे काले पुनरेव नास्तिकः स चापि कालोऽयमुपागतः शनैर्यदा मया नास्तिक वागुदीरिता निवर्तनार्थं तव रामकारणात् प्रसादनार्थं च मयैदरीरितं त्याशे श्रीमद्रामायणे वाल्मीकि आदिकाव्ये संजयसस्याम् अयोध्याकाण्डे सत्यप्रशंसा नाम नवाधिकशततमः सर्गः श्रीहरे नमः श्रीहरे नमः श्रीहरे नमः जानकीकान्तस्मरणं जय जय राम राम आञ्जनेय स्वामिनः जय।